गङ्गणपतये नमः। श्रीशनिरक्षास्तवः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। विनियोगः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपर्षिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरैर्नाम बलैर्युतं सुखी पुत्रे चिरायुश्च स भवेन्नात्र संशयः। अथ शनिभार्या शनिस्तोत्रम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजामहिषितुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यवर्धते। सुखसौभाग्यवर्धते। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। विनियोगः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपर्षिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं सौरैर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। अथ शनिभार्या शनिस्तोत्रम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल। स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं। छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया। कलही कण्टकी चापि अजामहिषितुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुखसौभाग्यवर्धते। सुखसौभाग्यवर्धते। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। विनियोगः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपर्षिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करः पातु भालं छायासुतोऽवतु। कोटराक्षोदृशौ पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं सौरैर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। अथ शनिभार्या शनिस्तोत्रम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल। स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं। छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजामहिषितुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यवर्धते। सुखसौभाग्यवर्धते। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। विनियोगः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपर्षिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरैर्नाम बलैर्युतं सुखी पुत्रे चिरायुश्च स भवेन्नात्र संशयः। अथ शनिभार्या शनिस्तोत्रम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषि तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यवर्धते। सुखसौभाग्यवर्धते। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। विनियोगः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपर्षिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरैर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। अथ शनिभार्या शनिस्तोत्रम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषि तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यवर्धते। सुखसौभाग्यवर्धते।